उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते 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 धन्वनो धन्वनो धन्वनो। परिते धन्वनो परिते धन्वनो परिते धन्वनो। हेतिरस्मान् वृणक्तु हेतिरस्मान् वृणक्तु हेतिरस्मान् वृणक्तु हेतिरस्मान् वृणक्तु। विश्वतः विश्वतः विश्वतः। परिते धन्वनो परिते धन्वनो परिते धन्वनो। हेतिरस्मान् वृणक्तु विश्वतः हेतिरस्मान् वृणक्तु विश्वतः हेतिरस्मान् वृणक्तु विश्वतः। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य अथो य अथो य ईषु दिस्तवारे ईषु दिस्तवारे ईषु धिस्तवारे। अस्मन्निधेहि तं अस्मन्निधेहि तं अस्मन्निधेहि तं। अथो य ईषुधिस्तवारे अथो य ईषुधिस्तवारे अथो य ईषुधिस्तवारे। अस्मन्निधेहि तं अस्मन्निधेहि तं। अथो य ईषुधिस्तवारे अस्मन्निधेहि तं। अथो य ईषुधिस्तवारे अस्मन्निधेहितम्। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। नमस्ते अस्त्वायुधायानातताय धृष्णवे। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो य इषुधिस्तवारे अस्मन्निधेहितम्। अथो य इषुधिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु। नमस्ते अस्तु। नमस्ते अस्तु। भगवन् विश्वेश्वराय। भगवन् विश्वेश्वराय। भगवन् विश्वेश्वराय। महादेवाय। महादेवाय। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। त्र्यम्बकाय। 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 त्रिपुरान्तकाय। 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 त्र्यम्बकाय। त्रिपुरान्तकाय। त्र्यम्बकाय। त्रिपुरान्तकाय। त्र्यम्बकाय। त्रिपुरान्तकाय। त्रिकाग्निकालाय। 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 कालाग्निरुद्राय। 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 त्रिकाग्निकालाय। कालाग्निरुद्राय। त्रिकाग्निकालाय। कालाग्निरुद्राय। त्र्यम्बकाय। त्रिपुरान्तकाय। त्रिकाग्निकालाय। कालाग्निरुद्राय। त्र्यम्बकाय। त्रिपुरान्तकाय। त्रिकाग्निकालाय। कालाग्निरुद्राय। त्र्यम्बकाय। त्रिपुरान्तकाय। त्रिकाग्निकालाय। कालाग्निरुद्राय। नीलकण्ठाय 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 मृत्युञ्जयाय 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 नीलकण्ठाय मृत्युञ्जयाय नीलकण्ठाय मृत्युञ्जयाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय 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 सदाशिवाय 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 सर्वेश्वराय सदाशिवाय सर्वेश्वराय सदाशिवाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। श्रीमन्महादेवाय नमः। श्रीमन्महादेवाय नमः। नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय। त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय। त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ शान्ति शान्ति शान्तिः।